श्रीगणेशबाह्यपूजा एलौवाच बाह्यपूजां वद विभो ग्रीष्मत्प्रकीर्तितां तेन मार्गेण विघ्नेशं भजिष्यसि निरन्तरम्। गार्ग्य उवाच आदौ च मानसीं पूजां कृत्वा गृत्समदो मुनिः बाह्यां चकार विधिवत्तां शृणुष्व सुखप्रदां हृदि ध्यात्वा गणेशानां परिवारादिसंयुतं नासिकारन्ध्रमार्गेण तं बाह्याङ्गं चकारः। आदौ वैदिकमन्त्रं स गणानां त्वेति सम्पठन् पश्चाच्छलोकं समुच्चार्य पूजयामास विघ्नपम्। गत्समद उवाच चतुर्बाहुं त्रिनेत्रं च गजास्यं रत्नवर्णकं पाशाङ्कुशादिसंयुक्तं मायायुक्तं प्रचिन्तयेत्। आगच्छ ब्रह्मणां नाथ सुरासुरवरार्चित सिद्धिबुद्ध्यादिसंयुक्त भक्तिग्रहणलालस। कृतार्थोऽहं तवागम नतः प्रभो विघ्नेशानुगृहीतोऽहं सफलो मे भवो भवत्। रत्नसिंहासनं स्वामिन् गृहाण गणनायक तत्रोपविश्य विघ्नेश रक्ष भक्तान् विशेषतः। सुवासिताभिरद्भिश्च पादप्रक्षालनं प्रभो शीतोष्णां वा करोमि ते गृहाणापादमुत्तमम्। सर्वतीर्थाहृतं तोयं सुवासितं सुवस्तुभिः आचमनं च तेनैव कुरुष्व गणनायक। रत्नप्रवालमुक्ताब्धैरनघैर्संस्कृतं प्रभो अर्घ्यं गृहाण हेरम्ब धीरदाननतोषकम्। दधि मधुघृतैर्युक्तं मधुपर्कं गजानन गृहाणाभावसंयुक्तं मया दत्तं नमोऽस्तु ते। पाद्ये च मधुपर्के च स्नाने वस्त्रोपधारणे उपवीते भोजनान्ते पुनराचमनं कुरु। चम्पकाद्यैर्गणाध्यक्ष वासितं तैलमुत्तमम् अभयङ्गं कुरु सर्वेश लम्बोदर नमोऽस्तु ते। यक्षकर्दमकाहृतश्चे विघ्नेश भक्तवत्सलः उद्वर्तनं कुरुष्व त्वं मया दत्तेर्महाप्रभो। नानातीर्थजलैर्डुण्डे शिखोष्णा बाहुरूपकैः कमण्डलूद्भवे स्नानं मया कुरु समर्पितैः। कामधेनुसमुद्भूतं पया परमपावनं तेन स्नानं कुरुष्व त्वं हेरम्ब परमार्थवित्। पञ्चामृतानां मध्ये तु जलैः स्नानं पुनः पुनः कुरु त्वं सर्वतीर्थेभ्यो गङ्गादिभ्यः समाहृतैः। दधिधेनुपयोद्भूतं मलापहरणं परं गृहाण स्नानकार्यार्थं विनायक दयानिधे। धेनोः समुद्भवं डुण्डे घृतं सन्तोषकारकं महामलापघातार्थं तेन स्नानं कुरु प्रभु। सारगं सत्कृतं पूर्णं मधुरसोद्भवं गृहाण स्नानकार्यार्थं विनायक नमोऽस्तु ते। इक्षुदण्डसमुद्भूतं शर्करां मलनाशिनीं गृहाण गृह्णानाथ त्वं तया स्नानं समाचर। यक्षकर्दमकादैश्च स्नानं कुरु गणेश्वर। आन्त्यं मलहरं शुद्धं सर्वसौगन्ध्यस्कारकं ततो गन्धाक्षतादीक्ष दूर्वाङ्कुरान् गजानन समर्पयामि स्वपास्त्वं गृहाण परमेश्वर। ब्रह्मणस्पत्यसूक्तैश्च एकविंशतिवारकैः अभिषेकं करोमि ते गृहाण द्विरदानन। तद आचमनीयं देव सुवासितजलेन च कुरुष्व गणनाथं त्वं सर्वतीर्थभवेन वै। वस्त्रयुग्मं गृहाण त्वमनर्घं रक्तवर्णकं
लोकलज्जाहरं चैव विघ्ननाथ नमोऽस्तु ते। उत्तिरीयं चित्रं वै नभस्ताराङ्कितं यथा गृहाणा सर्वसिद्धिस मया दत्तं सुभक्तितः। उपवीतं गणाध्यक्ष गृहाणा च तथा परं त्रैगुण्यं मय रूपं तुं प्रणव ग्रन्थिवन्दनं तथा सिन्दूरकं देव गृहाणा गणनायक अङ्गलेपन भावार्थं सदानन्द विवर्धनं नानाभूषणकानि तमङ्गेषु विविधेषु च भासुरस्वर्णरत्नैश्च निर्मितानि गृहाण भो। अष्टगन्धसमायुक्तं गन्धं रक्तं गजानन द्वादशाङ्गेषु ते तुण्डे लेपयामि सुचित्रवत् रक्तचन्दनसंयुक्तान् अथवा कुङ्कुमैर्युतान् अक्षतान् विघ्नराज त्वं गृहाणा फालमण्डते। चम्पकादिषु वृक्षेभ्यः सम्भूतानि गजानन पुष्पाणि समिमन्दार दूर्वादीनि गृहाण च। दशाङ्गं कुकुलं धूपं सर्वसौरभकारकं गृहाण त्वं मया दत्तं विनायक महोदर। नानाजातिभवं दीपं गृहाण गणनायक आज्ञानामलजं दीपं हरन्तं ज्योतिरूपकं चतुर्विधान् सम्पन्नं मधुरं लड्डुकाधिकं नैवेद्यं ते मया दत्तं भोजनं कुरु विघ्नप। सुवासितं गृहाणेदं जलं तीर्थसमारितं भुक्तिमध्ये च पानार्थं देवदेवेश ते नमः। भोजनान्ते करोद्वर्तं यच्छ कर्दमकेन च कुरुष्व त्वं गणाध्यक्ष पिबतोऽयं सुवासितं। दडिमं खर्जूरं द्राक्षां रम्भादीनि फलानि वै गृहाणा देवदेवेश नानामधुकरकाणि तु। अष्टाङ्गं देवताम्बूलं गृहाणा मुखवासनम् असत्कृद्विघ्नराजत्वं मया दत्तं विशेषतः। दक्षिणायां काञ्चनाद्यां तु नानाधातुसमुद्भवं रत्नाद्यै सम्मुतां डुण्डे गृहाणा सकलप्रिया राजोपचारकाद्यानि गृहाणा गणनायक। दानानि तु विचित्राणि मया दत्तानि विघ्नप तथा आभरणं तेह मर्पयामि विधानता। उपचारैश्च विविधैः तेन तुष्टो भव प्रभो। ततो दूर्वाङ्कुरान् डुण्डे एकविंशतिसंख्यकान् गृहाणा न्यूनसिद्ध्यर्थं भक्तवत्साल्य कारणात् नानादीपसमायुक्तं नीराजनं गजानन गृहाणा भावसंयुक्तं सर्वाज्ञानविनाशन। गणानां त्वेति मन्त्रस्य जपं सहस्रकं परं गृहाणा गणनाथत्वं सर्वसिद्धिप्रदो भव। आर्तिक्यं च सुकर्पूरं नानादीपमयं प्रभो गृहाणा ज्योतिषां नाथ तथा नीराजयाम्यहं। पादयोस्ते तु चत्वारि नाभौ द्वे वर्धने प्रभो एकं तु सप्तवारं वै सर्वाङ्गेषु निरञ्जनं। चतुर्वेद भवेर्मन्त्रे गाणपत्यैर्गजानन मन्त्रितानि गृहाणत्वं पुष्पपत्राणि विघ्नप। पञ्चप्रकारकैस्तोत्रैर्गाणपत्यैर्गणाधिप निस्तौमि त्वां देन सन्तुष्टो भवभक्तिप्रदायक। एकविंशतिसङ्ख्यं वा त्रिसङ्ख्यं वा गजानन प्रादिच्छिन्यं गृहाणत्वं ब्रह्मन् ब्रह्मेश भावन। साष्टाङ्गं प्रणतिनाथ एकविंशतिसंहितां हेरम्ब सर्वपूज्य त्वं गृहाण तु मया कृतं। न्यूनातिरिक्तभावार्थं कञ्चिदूर्वाङ्कुरान् प्रभो समर्पयामि तेन त्वं साङ्गं पूजां करुष्वताम्। त्वया दत्तं स्वहस्तेन निर्माल्यं चिन्तयाम्यहं शिखायां धारयाम्येव सदा सर्वप्रदं च तत्। अपराधान् संख्यातान् क्षमस्व गणनायक भक्तं कुरु च मां चुण्डुण्डे तव पादप्रियं सदा।
त्वं माता त्वं पिता मे वै सुहृत्सम्बन्धिकादयः त्वमेव कुलदेवश्च सर्वं त्वं मे न संशया जागत्स्वप्नसुषुप्तिभिर्देहवाङ्मयेन सहीकृतं सांसर्गिकेण यत्कर्म गणेशाय समर्पये बाह्यं नानाविधं पापं महोग्रं तल्लयं व्रजेत् गणेशापादतीर्थस्य मस्तके धरणात् किल पादोदकं गणेशस्य पीतं मर्त्येन तत्क्षणात् सर्वान्तर्गतजं पापं नश्यते गणनातिगं गणेशोच्छिष्टगन्धं वै द्वादशाङ्गेषु चर्चयेत् गणेशतुल्यरूपः स दर्शनात् सर्वपापः यदि गणेशपूजादौ गन्धभस्मादिकं चरेत् अथवोच्छिष्टगन्धं तु नो चेत् तत्र विधिं चरेत् द्वादशाङ्गेषु विघ्नेशं नाम मन्त्रेण चार्चयेत् तेन सोऽपि गणेशेन शमो भवति भूतले मूर्ध्नि गणेश्वरं चादौ ललाटे विघ्ननायकं दक्षिणे कर्णमूले तु वक्रतुण्डं समर्चयेत् वामे कर्णस्य मूले वै चैकदन्तं समार्चयेत् कण्ठे लम्बोदरं देवं हृदि चिन्तामणिं तथा बाह्वौ दक्षिणके चैव हेरम्बं वामबाहुके विकटं नाभिदेशे तुं विनायकं समर्चयेत् कुक्षौ दक्षिणगायां तु मयूरेशं समार्चयेत् वामकुक्षौ गजास्यं वै पृष्ठे स्वानन्दवासिनीं सर्वाङ्गलेपनं सस्तं चित्रितमष्टगन्धकै गणेशानां विशेषेण सरभद्रस्य कारणात् ततोच्छिष्टं तु नैवेद्यं गणेशस्य भुनज्यमहं भुक्तिमुक्तिप्रदं पूर्णं नानापापनिकृतनं गणेशस्मरणनैव करोमि कालखण्डनं गणपत्यैश्च संवासः सदा मेस्तु गजानन गार्ग्य उवाच एवं गीत्समदश्चैव चकार बाह्यपूजनं त्रिकालेषु मया योगी सदा भक्तिसमन्विता तथा कुरुषु महीपाल गणपत्यो भविष्यति यथा गत्समदा साक्षात् तथा त्वमपि निश्चितम् इति श्रीगणेशबाह्यपूजा सम्पूर्णम्।